औषधी वनस्पतीनां विषये ज्ञानं प्राप्स्यामः। भगवन् वयम् एतत् ज्ञानं कथं प्राप्स्यामः? अस्माकं महाविद्यालये चरक उद्यानम् अस्ति। तत्र गत्वा प्रत्यक्षदर्शनद्वारा अध्ययनं करिष्यामः। मार्गदर्शनं कः करिष्यति भगवन्? उद्याने उपस्थितः आचार्यः भवन्तः सर्वविस्तारतः बोधयिष्यति। सतत आपल्या आजूबाजूला वाढत असतो. मोठे असतात. त्यातून आपल्याला रक्षणाय अपि उपदिशति। आयुर्वेदे प्रकृत्या सह मानव जीवनस्य गाढसम्बन्ध अस्ति। तस्मात् औषधवनस्पतयः आयुर्वेदस्य आधारशक्ति आद्यास्मिन् संस्कृतनाटके तासाम् औषधवनस्पतीनां महत्त्वम् अयं दर्शनम्। अश्वगंधाविषये कथयामि। अश्वगंधा कषायतिक्तरसयुक्ता उष्णवीर्या कषायविपाका अस्ति। गुरुत्वेन स च आयुर्वेदा बल्यरसायनद्रव्येषु श्रेष्ठा इति प्रसिद्धा। कफहरत्वात् शरीरस्य स्थैर्यं ददाति, मनसि शान्तिं जनयति, निद्रा सुखयति, ओजवर्धयति च। उपयुक्त अंगम किम्? अश्वगंधाया मूलं प्रमुखम् उपयुक्तम् अस्ति। अश्वगंधाया गुणः किम्? गुरुस्निग्ध बल्यरसायनी वृक्षामेत्या शमनी च। नमः सर्वेभ्यः। अद्य अहं शतावरीविषये कथयामि। शतावरीरसः मधुरकषायश्च, शतावरीवीर्यः शीतवीर्यः, शतावरीविपाकः मधुरविपाकः, गुरुस्निग्धरसायनी च शतावरी। शतावरी उपयोगी सा ओजवर्धयति, वात पित्त दोष शमयति। शतावर्या उपयुक्त अंगः कः? शतावर्या मूल औषध निर्माणे मुख्यं। चूर्ण कल्क इत्यादि उपयुक्त अंग। अतः अहम् आमलकी विषये कथयामि। सा कषायरसा अम्लस्वभावः शीतवीर्या च भवति। सा पाचनशक्ति वर्धयति, रक्तं शुद्धयति, बलं ददाति। आयुर्वेदे उच्यते आमलकी रसायनी सर्वश्रेष्ठा अस्ति। आमलकी उपयुक्त अंगम किम्? आमलकीयाः सर्वभागम् उपयुक्तम् अस्ति। फलं खाद्य, त्वचि तैलं, बीजानि औषधिनिर्माणे उपयोगी भवति। आमलकीयाः उपयोगः कः? आमलकीयाः आरोग्ये, सौन्दर्ये, औषधनिर्माणे च उपयोगी अस्ति। अस्मिन् नाटके वयम् आमलकी, शतावरी, अश्वगंधा इत्येतासाम् औषधिवनस्पतीनां महत्त्वम् अवगतम्। एताः वनस्पतयः स्वास्थ्यवर्धनाय, रोगप्रतिरोधाय च अत्यन्त उपयोगिन्यः सन्ति। तस्मात् एतासां संरक्षणम् उपयोगः च युक्तः करणीयः। आयुर्वेदः अस्माकं जीवनस्य मार्गदर्शकः अस्ति। धन्यवादः।